परिवर्तनं पुनः परिसंवर्धनमपि अस्ति। तादृशपरिषदः एषः महोदयः अध्यक्षः अस्ति। अस्माकं प्रार्थनाम् अङ्गीकृतवान्। अत्र देहल्याः अत्र सम्प्राप्तः अस्माकं सर्वेषामपि ये भावि नागरिकाः संस्कृतछात्राः सन्ति अत्र तेषां छात्राणाम् उद्बोधनाय मार्गदर्शनाय अत्र इमे त्रयः अपि स्वस्वक्षेत्रे कृतभूरि परिश्रमाः इमे अस्मान् सर्वान् अपि अस्मत् सम्पूर्ति समारोहेऽस्मिन् शोभां वर्धयन्तः अत्र विराजन्ते। तेभ्यः पुनः पुनः स्वागतं व्याहरामः। अस्माकं प्रार्थनाम् अङ्गीकृत्य विभिन्न विद्यालयेभ्यः अध्यापकाः अत्र सोपस्थिताः सन्ति, छात्राः सोपस्थिताः सन्ति। ये छात्राः पुरस्कृत छात्राः सन्ति, प्रतियोगितासु भागं गृहीत्वा पुरस्कारं लब्धवन्तः, तत्तादृशाः पुरस्कृताः छात्राः अत्र आगताः। तेषां पुरस्कार वितरणम् अस्मिन्नेव सत्रे वयं क्षणान्तरे दास्यामः, पश्यामः। तेषां प्रतिभामपि किञ्चित् द्रष्टुं वयं शक्नुमः। एषः संस्कृत सप्ताह महोत्सवः अस्माकं देशस्य एव न विश्वस्यापि अयं संस्कृत सप्ताहः अस्ति। विश्व संस्कृत दिवसः श्रावण पूर्णिमायाम् अस्माभिः सर्वैरपि आचरितः। प्रतिवर्षं वयम् आचरामः। अस्मिन् पवित्रे दिवसे वयं भारतस्य ज्ञानतत्त्वस्य बीजम् अथवा प्राणभूतम् आत्मभूतं यत् संस्कृतमस्ति तस्य संस्कृतस्य सप्ताहः अस्माभिः सर्वत्र सम्मान्यते। ये संस्कृतम् अधीयानाः सन्ति, ये संस्कृतं न अध्येतुम् इच्छन्ति, ये संस्कृतं न अधीतवन्तः न इच्छन्ति, तादृशाः अपि सम्प्रति भारतीय ज्ञानं प्रति आकृष्टाः सन्तः भारतीय ज्ञानं किम् अस्ति, तस्य ज्ञानस्य ज्ञानं कथं भवितुमर्हति, प्राप्तिः कथं भवितुमर्हति इति अद्यत्वे येषु दिवसेषु अथवा वर्षद्वये वर्षत्रयात् आरभ्य राष्ट्रीय शिक्षा नीतेः आधारेण भारतीय ज्ञान परंपरायाः संदर्भे सर्वेषां भारतीयानां वैदेशिकानां सर्वस्मिन्नपि देशे काचित् दृष्टिः विकसमाना अस्ति। तस्याः दृष्टेः प्राणभूताः संस्कृतज्ञाः। अतः संस्कृतज्ञाः ये वयं स्मः, ये संस्कृतम् अध्येतुम् अत्र उपस्थिताः सन्ति, अस्माकं परिसरम् आगत्य अस्माकं विश्वविद्यालये अध्ययनरताः सन्ति, तेषां कारणेन तत् ज्ञानप्राप्तिः कदाचित् कालान्तरे हस्तान्तरितं भवितुम् अर्हति। अतः इमे बालाः, अद्यतन इमे संस्कृत छात्राः श्वस्तन संस्कृत विद्वांसः भवितुं शक्नुवन्ति। अतः एतेषां भविष्यम् उज्ज्वलं कर्तुमपि समये समये वयं ज्ञानस्य परिष्करणं करणीयम् अस्माभिः। पुनः समये समये संस्कृतस्य सम्माननं करणीयं, संस्कृतस्य वैभवं, संस्कृतस्य वैशिष्ट्यं, संस्कृतस्य महत्त्वं ज्ञापनीयं। तदर्थमपि एषः सप्ताहः प्रतिवर्षम् अस्माभिः श्रावणमासे सम्मान्यते। एतस्मिन् सम्मानन कार्यक्रमे वयं बाह्य जनानपि आकृष्टुम् इच्छामः, बाह्य सामाजिकान् अपि योजयितुम् इच्छामः, बाह्य विदुषः अपि योजयितुम् इच्छामः। स्वस्वक्षेत्रे कार्यं कृत्वा भूरि परिश्रमाः अपि एते बहवः सन्ति। तादृशानाम् अपि अत्र आह्वानेन ते अपि अस्माकं वैभवं पश्यन्ति, अस्माकं चिन्तनं शृण्वन्ति, अस्माकं योजनाः ज्ञास्यन्ति, अस्माकं विश्वविद्यालयस्य सन्दर्भे तेषामपि योगदानं, तेषामपि मार्गदर्शनं, तेषामपि योजनाः अत्र भवितुमर्हन्ति। अतः पारस्परिक सम्बन्धार्थम् एषः सप्ताह महोत्सवः वयं महता वैभवेन सम्मानितः। मध्ये वृष्टिरपि आसीत्, अस्मिन्नपि दिने वृष्टिः अभवत्।
अस्मिन् सन्दर्भे अपि बहुत्र बहुषु विद्यालयेषु छात्राः अहमहमिकया भागं गृहीतवन्तः। वयं पुरस्कारान् निर्णेतुं न शक्तवन्तः। तादृश स्थितिः इदानीम् अस्ति। तादृशाः छात्राः अत्र उपस्थिताः सन्ति। तान् छात्रान् अहं बोधयितुम् इच्छामि। भवन्तः अस्मिन् विश्वविद्यालये पठितुं लक्ष्यं स्थापयन्तु। इदानीं विद्यालये सन्ति, पुनः महाविद्यालयं भवति। महाविद्यालयस्थाने अस्माकं विश्वविद्यालयस्य अयं परिसरः भवद्भिः चेतव्यः इति भवतः सर्वान् अपि अहं प्रेरयामि। भवन्तः सर्वेपि अस्य परिसरस्य छात्राः स्युः। जो बच्चे यहाँ विद्यालय में संस्कृत लेकर संस्कृत में श्लोक, सुभाषित, संख्या, शब्द रूप, धातु रूप सब कंठस्थ करके संस्कृत अध्ययन में रत है, उन सभी छात्रों को, भावी नागरिकों को मैं सूचना देना चाहता हूं, प्रेरित करना चाहता हूं। आप इस बृहत विश्वविद्यालय के हमारे इस जयपुर परिसर में पढ़ने के लिए इच्छा रखें, लक्ष्य रखें। मैं बड़े होकर इस विश्वविद्यालय में छात्र बनूंगा, इसी विश्वविद्यालय में अध्ययन करके प्रोफेसर बनूंगा। ऐसे लक्ष्य लेकर आप पढ़िए, आपका भविष्य उज्जवल है। आपका भविष्य इसलिए उज्जवल है, संस्कृत का बहुत आने वाले दिनों में विकास आप देखेंगे। विकसित भारत में संस्कृत का स्थान अनूठा। इस स्थान को प्राप्त करने के लिए आपकी पीढ़ी तैयार रहे, इसलिए आपके लिए मैं स्वागत करता हूं। आप सब संस्कृत के अध्ययन में रुचि लीजिए और संस्कृत रुचिपूर्वक पढ़कर इस विश्वविद्यालय में आकर अध्ययन करके बड़े बड़े विद्वान लोगों के शरण में आप संस्कृत विद्या को प्राप्त करें। आप सबका मैं संस्कृत सप्ताह महोत्सव का शुभाशय और आप सबका पुरस्कृत जो छात्र इधर उपस्थित है, आप सबको मैं संस्कृत अध्ययन के लिए जो याद किया है वो हमेशा हमेशा याद रखने के लिए कोशिश कीजिए। अध्ययन से ही, अभ्यास से ही आपकी विद्या आपके मस्तिष्क में चिरस्थायी रहे। जय हिंद। आप सबका स्वागत है। आप आए हैं हमारे बीच। इतने तीन त्रिमूर्ति अपने अपने क्षेत्र में अत्यंत प्रसिद्ध है। वे लोग आपको उद्बोधित करेंगे। मैं आपकी सबकी तरफ से मैं स्वागत करते हुए विराम लेता हूं। जय तो संस्कृतम, जय तो भारत।